हरि ओम। सर्वेभ्यः नमस्कारः। अद्य वेद संस्कृत द्वारा आरंभित संस्कृत संभाषण शिक्षा वेदिकायां सर्वेभ्यः स्वागतं व्याहरामि। इदानीम् अस्माकं सञ्चालकः अनन्तकुमारः न आगमिष्यति, तत्कारणतः अहमेव चालयामि। कृपया सहयोजनं ददातु इति प्रार्थना। आरम्भसमये प्रथमं वयम् अस्माकं देशभक्तिगीतं गायामः। अन्नपूर्णा महोदयम् आह्वयामि, महोदयाम् आह्वयामि। अन्नपूर्णा महोदये, कृपया वन्दे मातरं गीतं गायतु। नमस्कारः महोदय। वन्दे मातरं, वन्दे मातरं, सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरं। शुभ्रज्योत्स्ना पुलकितयामिनीं पुल्लकुसुमित द्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरं, वन्दे मातरं। नमस्कारः महोदय। धन्यवादः अन्नपूर्णा भगिनी, नमस्कारः। इदानीम् अहं शारदा भगिनीम् आह्वयामि। कृपया प्रार्थना गीतानि गायतु। नमस्कारः। हरिः ओम्। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदि सादनम्। ॐ श्री महागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रवतु। ॐ श्री महासरस्वती देव्यै नमः। गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि। नमो गुरवे, न गुरोः परमं शिशुरस्मि गुरोः, मथुरस्मि गुरौ मां पाहि गुरो। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्य कृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेद विभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतंगमय। ओम शांति शांति शांतिः। मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव, अतिथि देवो भव। ओम सहनाववतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्वी नावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। हरिः ओम। धन्यवादः शारदा भगिनी। नमस्कारः। नमस्कारः।
इदानीम् अद्य कार्यक्रमम् आरम्भं कुर्मः। प्रथमम् अहं सुरेश महोदयम् आह्वयामि। अखिलेश बाबू महोदय, कृपया बेतालकथा लिङ्क् स्थापयतु। सुरेश बाबू महोदय, एकनिमिषम्। ग्रूप् माध्यमे प्रेषयतु। संस्कृतव्याकरणपाठशाला ग्रूप् मध्ये। न न करोति कर्तुं न शक्नोति वा? अस्तु। पश्यन्ति खलु महोदय? प्रेषितवान् भवान्। अहं स्थापयामि। किञ्चित् ताडयतु। स्थापयामि। कथा स्थापयामि।
भवन्तः पश्यन्ति खलु? आं महोदय। इदानीं बेतालतल कुत्र अस्ति? इति बेतालतल अस्ति। वयं कुत्र शक्तवन्तः? सम्यक् दर्शयति। कुतः पर्यन्तं पठितवन्तः वयं? किन्तु जनकस्य परिश्रमः तदाचिमेव इति चिन्तयन् सुदर्शन सुखः दृष्ट्वा तया शास्त्रपरिहारं कोऽपि अस्ति वा इति पृष्टवान्। ननु भो, किन्तु जनकस्य परिमितिरहितं दानदानं दृष्ट्वा पुत्राः हे सुख अन्यतः यत्किमपि पृच्छतु ददामि, किन्तु स्वातन्त्र्यं दत्त्वा भवता विना अहं जीवितुं न शक्नोमि इति सुदर्शनः दृढत्वा उक्तवान्। अनन्तरमपि अनेकवारं सुखः स्वातन्त्र्यं ददातु इति पृष्टवान्, किन्तु सुदर्शनः न अङ्गीकृतवान्। एकदा सुदर्शनः कार्यान्तरे मग्नः पञ्जरस्य द्वारं पिधातुं विस्मृतवान्, किन्तु सुखः उड्डीय न गतवान्। इतः पर्यन्तं पठितवन्तः वयम्। आं महोदय, इतः पर्यन्तम् अहं कस्मिन् वंशे जातः अहम् अत्र आरम्भं कुर्मः। अहं कस्मिन् वंशे जातः। पूर्वश्लोके एतद् दृष्ट्वा सुदर्शनः आश्चर्येण सुखं पृष्टवान्। भवान् स्वातन्त्र्यम् इच्छति? इदानीं पञ्जरस्य द्वारम् उद्घाटितम् एव आसीत्, किमर्थम् उड्डीय न गतवान् इति उक्तवान्। पूर्वकथा किमस्ति, कोऽपि वक्तुं शक्नोति वा? पूर्वकथा किमस्ति, कः वक्तुं शक्नोति? शारदा माता, प्रसादराव महोदय आगतवान् वा? कोऽपि अन्य वक्तुं शक्नोति वा? पूर्वकथा किमस्ति? स्वल्प वाक्येन। प्रयत्नं न करोति वा? करोति महोदय। करोतु, कोऽपि प्रयत्नं करोतु। एकदा सुदर्शनः अवदत्, शुकं तु साधारणतया शुकं न वदति किल, त्वं सम्यक् वदति, किं कारणं? शुकः अवदत्, पूर्वम् एकः राजा आसीत्, सः शुकरूपेण व्यवहरन्ति, तस्य सन्तानं हिमालये अस्ति, मम तस्य सन्तानम् अस्ति, अहं तस्य सन्तानम् अस्ति। शुकः अति बहुवारं वदति, मां स्वेच्छां ददातु, किन्तु सुदर्शनः न ददाति। एकदा सुदर्शनः बहिरागतुं पञ्जरस्य द्वारं न उद्घाटितवान्, किन्तु शुकः न उड्डीयते। सुदर्शनः वदत्, किं कारणं त्वं न बहिः गतवान्? तस्य शुकः वदत्। अस्तु, तो एकः सुखः कारणेन सुदर्शन धनिकः तस्य आरोग्यं सम्यक् अकरोत् प्रथमम् इति खलु? आम् महोदय। तदनन्तरं पुत्राः
प्रेरणा कृते सुदर्शनः पुनः सुखेन सह सुखं सम्प्रदिश्य तस्य दानधर्मकार्यक्रमम् आरम्भं कृतवान्। तदनन्तरं पुत्राः इति चिन्तितवान्, पिता सर्वं दानं करोति इति कथं चलति इति उक्त्वा पुनः किञ्चित् धनिकस्य धनिकं सम्पत्तिं कृतवान्। तदनन्तरं धनिकः सम्यक् कार्यं चालयितुम् आरम्भं कृतवान्, परन्तु सुखः प्रार्थयति, अहं भवतः आरोग्यं सम्यक् कृतवान्, मां स्वातन्त्र्यं ददातु इति सुखः उक्तवान्। धनिकः अंगीकारं न कृतवान्। अहं भवतः विना अहं जीवितुं न शक्नोमि, तो अहं भवन्तं स्वातन्त्र्यं न ददामि इति उक्तवान्। परन्तु एकं दिनं सः पञ्जरस्य द्वारं पिधातुं विस्मृतवान्, परन्तु सुखः बहिः न गतवान्। तो सुदर्शनस्य आश्चर्यं, सुदर्शनः पृष्टवान्, सुखं पृष्टवान्, हे सुखे, हे सुख, भवान् किमर्थं न बहिः गतवान्? पञ्जरस्य द्वारम् उद्घाटितमेव, स्वातन्त्र्यम् इच्छन्ति खलु, भवान् किमर्थं न गतवान्, उड्डीय न गतवान् इति पृष्टवान्। तदनन्तरं कथा इदानीं पठामः। सो कः का पठितुं इच्छन्ति, कोऽपि अग्रे आगच्छतु, आरम्भं करोतु। कः इच्छन्ति? अहं पठामि महोदय। आगच्छतु। एतद् दृष्ट्वा सुदर्शनः आश्चर्येण शुकं पृष्टवान्, भवान् स्वातन्त्र्यम् इच्छति, इदानीं पञ्जरस्य द्वारम् उद्घाटितम् एव आसीत्, किमर्थम् उड्डीय न गतवान्? एतावत् पर्यन्तं समाप्तं महोदय। अहं कस्मिन् वंशे जातः इति पूर्वमेव उक्तवान्। अहं दुष्टकार्यं कर्तुं न शक्नोमि, भवान् बहुधनं दत्वा मां क्रीतवान्, अतः मम उपरि सर्वविधाः अधिकाराः सन्ति। भवान् मनःपूर्वकम् अनुमतिं न ददाति चेत् अहं गन्तुं न इच्छामि। अहं उत्तमवंशजातः, दुष्टकार्यं कदापि न करोमि। भवान् मम बहुधनं दत्वा क्रीतवान्। यदापि पिञ्जरस्य द्वारम् उद्घाटितम् अस्ति अपि अहं न बहिः आगतवान्। अधर्मकार्यं न कदापि न करोमि। अधर्मकार्यं कदापि न करोमि, तत्कारणात् न गतवान् इति उक्तवान्, इति सुखः उक्तवान्। सो अहं गन्तुं न इच्छामि, न्यायमार्गं त्यक्तुं मनः न इच्छति च इति शुकः उक्तवान्। न्यायमार्गम् अन्यः पठतु, कोऽपि अन्यः न्यायमार्गं त्यक्तुं मनः न इच्छति। अन्यायमार्गं कदापि अहं गच्छति इति
गच्छामि। एकं निमिषं ఎవరు ఇంకెవరు మాట్లాడతారు ఎవరు अहं ముందుకు पठामि రాండి कोऽपि अग्रे आगच्छतु महोदय अहं पठामि अहं महोदय। पठामि अहं पठामि महोदय। रामकृष्ण हा आं पठतु महोदय। पठतु। नमस्कारः, सर्वेभ्यः नमस्कारः। अनन्तरं सुदर्शनः पञ्जरस्य पिधानकार्ये श्रद्धां न अवहत्। एकदा शुकः, हो श्रीमन्, भवान् द्वारपिधानविषये अश्रद्धां मा करोतु। पुनः पुनः अवकाशः लभ्यते चेत् मम मनः दुर्बलं भवति। एतादृश दोषेण एव साधुजनाः अपि दुष्टाः भवन्ति। अहम् अपि कदाचित् उड्डयनं करोमि चेत् नास्ति आश्चर्यम् इति उक्तवान् शुकः। सुदर्शनः संशयेन शुकं दृष्ट्वा महावंशी यस्य भवतः निर्गमनबुद्धिः कथं जायते इति पृष्टवान्। किमस्ति अर्थं किमस्ति? तदनन्तरं सुदर्शनः द्वारं पञ्जरस्य द्वारं पिधातुं निर्लक्ष्यं करोति, अश्रद्धा करोति। ततः श्रद्धा नास्ति, ज्ञातः एव विधानं न करोति। ततः शुकः वदति, हे सुदर्शन इति तथैव अश्रद्धा मा करोतु। तद् अश्रद्धा मा करोतु। अश्रद्धा करोति चेत् द्वारं मम मनः दुर्बलं भवतु, कदापि भवेत्। अहं दुष्कार्यं कर्तुम् इच्छति न इच्छति अपि दुर्बलं भवति। तत्समये अहं उड्डयनं करोमि चेत् इति आश्चर्यं न भवति। अतः सर्वेषां द्वारं पिधानं करोतु इति सुदर्शनः इति सुखः वदति उक्तवान्। ततः सुदर्शनः पृच्छति, त्वम् उक्तवान् तव वंशः त्वं महावंशी जातः इति उक्तवान्। महावंशी जातः शुकः जननं भूत्वा कथम् अकार्यं कर्तुं शक्नोति? अकार्यं कर्तुं बुद्धिं किमर्थं जायते, कथम् आगच्छति इति पृष्टवान्। अस्तु अस्तु। अन्यजनः वसुन्धरा माता? आं महोदय, पठामि वा महोदय? पठतु। पठामि वा महोदय? पठतु। एतत् सर्वं सुदर्शनः पत्नी पुत्रान् प्रति निवेदितवान्। एषः उपायकारी सुखः। अनेन भवतः अस्माकं कुटुम्बस्य च यत्किमपि महोदय यत्किमपि अहितम् अवश्यं भवति इति ते उक्तवन्तः। कुत्र भवति पठति? अनन्तरमपि पठामि वा महोदय? न इति उक्तवान् सुखः। सुदर्शन
संशयेन सुखः दृष्ट्वा महावंशी यस्य भवतः निर्गमनं कथं जायते इति पृष्टवान्। तदा सुखः, तथा पुनः पठतु। अस्तु तदा महोदय। सुखः, तदा पुनः तदा पठतु। सुखः आर्यं आर्य आर्ये अनेके आर्या आर्या हे आर्या। अस्तु। तदा सुखः आर्य अनेके जनाः दोषं कर्तुं नैव इच्छन्ति, किन्तु वातावरणेन लुब्धाः भवन्ति। यद्यपि अहं विक्रमार्कवंशीयः अस्मि, तथापि विक्रमार्कसदृशं धीरत्वं मम नास्ति। कृपया मां लुब्धं मा करोतु। द्वारपिधान विषये जागरूकतया अस्तु इति उक्तवान्। अर्थं किमस्ति? सुखः महोदय, अर्थं वदतु। अनन्तरं सुखः वदति, आर्य साधारणतया जनाः दोषं न करोति, साधारणरीत्या जनाः न इच्छन्ति, वातावरणेन लुब्धाः भवन्ति। अर्थं न ज्ञातवती महोदय। यदि अवकाशमस्ति चेत् जनाः लब्धाः भवन्ति, अवकाशं नास्ति न विकारोऽपि विकारः अवकाशमस्ति चेत् विकाराः भवन्ति खलु। अस्तु अस्तु। जनाः भवन्ति, यः विकारः न भवति सः धीरः इति सूक्ति पठितवान् खलु। आं महोदय। विकारहेतोः सति न विक्रियते सः धीरः, सः एव धीरः इति सूक्ति न पठितवती? आं महोदय, पठितवती महोदय। यद्यपि अहं विक्रमार्कवंशीयः जातः, तत् कारणेन अवकाशः अस्ति चेत् अहं पञ्जरस्य बहिः न बहिर्गतुम् इच्छामि। जागरूकतया, तत् कारणे भवान् जागरूकतया भवतु इति उक्तवती। अहं विक्रमार्कसदृशः धीरः नास्ति। आम्, अहं विक्रमार्कसदृशः धीरः नास्ति, परन्तु विक्रमार्कवंशीयः अस्मि, परन्तु विक्रमार्कसदृशः धीरः नास्ति। तत् कारणात् मम हृदयं लुब्धं भवेत्। तो तत्कारणात् कृपया पञ्जरस्य द्वारं पिधातु सर्वदा, अन्यथा मया अधर्मकार्यं भवेत् इति मम चिन्ता अस्ति इति उक्तवान् सुखः। इति उक्तवान्। अस्तु महोदय। अग्रे कः पठति? कोऽपि हस्तं दर्शयतु कृपया। अहं पठामि। पठतु रत्नं महोदय, पठतु। एतत् सर्वं, नमस्कारः। एतत् सर्वं सुदर्शनः पत्नी पुत्रान् प्रति निवेदितवान्। एषः अपायकारी सुखः। अनेन भवतः अस्माकं कुटुम्बस्य च अहं न यत्किमपि अहितम् अवश्यं भवति इति ते उक्तवन्तः। एतत् सर्वं सुदर्शनः पत्नी पुत्रान् प्रति निवेदितवान्। एतत् सर्वं सुदर्शनः पत्नी पुत्रान् प्रति निवेदितवान्। एषः अपायकारी शुकः। अनेन भवतः अस्माकं कुटुम्बस्य च यत्किमपि
अहितम् अहितुम् अवश्यं भवति इति ते उक्तवन्तः. అంటే వాళ్ళ ఇంట్లో వాళ్ళందరూ కూడా ఇది అపాయకారి మంచిది కాదు ఉండను అని చెప్పేసి చెప్తారు. एषः अपायकारी सुखः अनेन भवतः अस्माकं कुटुम्बस्य अहितं यत्किमपि अहितम् अवश्यं भवति इति ते उक्तवन्तः. ते उक्तवन्तः पत्नीपुत्राः उक्तवन्तः. पत्नीपुत्राः उक्तवन्तः खलु. पत्नीपुत्र उक्तवन्तः. पत्नीपुत्राः उक्तवन्तः. महोदय अद शुकः न अपायकारी स ते चिन्तयन्ति सुखः अपायकारी. तत्त्वतः शुकः न अपायकारी परन्तु ते वदन्ति तदेव वदन्ति. तदनन्तरं कोऽपि अन्य पठतु. वदामि वा महोदय? अहं पठामि महोदय. अनन्तलक्ष्मी महोदय पठामि वा? पठतु अनन्तलक्ष्मी महोदय. काकतालीयरूपेण 5 दिनेषु सुदर्शनः केनचित् रोगेण पीडितः अभवत्. अनन्तलक्ष्मी महोदय एकवारं. आं महोदय. रत्नं महोदय किं वक्तुम् इच्छति? अहं सम्यक् न दृष्टवती इति कारणेन अहं न पठामि. पठितवती भवतः परिच्छेदः समाप्तः इति कारणात् अन्यः पृच्छामि. भवती सम्यक् पठितवती, चिन्ता मास्तु. धन्यवादः. सम्यक् पठितवती. अस्तु, पुनः अग्रे पठितुं शक्नोति, चिन्ता मास्तु. अनन्तलक्ष्मी महोदय पठतु. महोदय. काकतालीयरूपेण 5 दिनेषु सुदर्शनः केनचित् रोगेण पीडितः अभवत्. केनापि औषधेन रोगनिवारणं न अभवत्. तदा वैद्यः सुदर्शनं प्रति भवतः रोगस्य निवारणं केवलं राजगन्धि नामिकया मूलिकया एव शक्यं, किन्तु एतस्मिन् राज्ये सा मूलिका न लभ्यते इति उक्तवान्. वैद्यस्य वचनं श्रुत्वा शुकः स्वातन्त्र्यं ददामि इति आश्वासनं दत्तं चेत् अहं राजगन्धिमूलिकाम् आनयामि इति उक्तवान्. अर्थं किमस्ति? विवरणं ददातु. काकतालीयरूपेण काकतालीयरूपम् अर्थात् किम्? अकस्मात् एकसमये द्वे कार्ये भवति विना किमपि सम्बन्धेन. एकसमये द्वे कार्ये विना सम्बन्धेन. మాకు శిక్షాలో వచ్చిన ఇదే కదా మహోదయ. यादृच्छिकेन 5 दिनेषु सुदर्शनः केनचित् रोगेण पीडितः अभवत्. केनापि औषधेन किमपि औषधेन रोगनिवारणं न अभवत्. तदा वैद्यः सुदर्शनं प्रति किमपि वक्तुं न शक्नुमः. केनापि सम्यक् एव किमपि अर्थात् प्रथमाविभक्ति अभवत् खलु. केनापि वक्तुम् आवश्यकम्.
केनापि बहवः औषधान् उपयोगं कृतवन्तः, परन्तु तथैव विवरणं दातुं शक्नुमः। बहूनि औषधानि उपयोगं कृतवन्तः, परन्तु कृतवन्तः, परन्तु रोगनिवारणं न अभवत्। रोगनिवारणं न अभवत्। तदा वैद्यः सुदर्शनं प्रति अवदत्, भवतः रोगस्य निवारणं केवलं वैद्यः उक्तवान् भवतः महोदय रोगनिवारणं रोगनिवारणं केवलं राजगन्धी नामकया मूलिकया एव शक्यम्। किन्तु तत् औषधमूलिका एतस्मिन् राज्ये न लभ्यते। तदा वैद्यस्य वचनं श्रुत्वा शुकः उक्तवान्, मया स्वातन्त्र्यं ददातु, अहं तत् मूलिकां आनयितुं भवान् ददामि इति उक्तवान्। शक्नोमि, आनयित्वा अहं तत् राजगन्धिमूलिकां आनयित्वा ददामि इति उक्तवान्। सर वै कोऽपि अन्यः वदति, शारदामाता वदतु। सर पंचशदिनेषु वै नाट् पंचदिनेषु, वै द डिफरेंस? पंचशदिनेषु पंचशब्दस्य सप्तमी, दिनशब्दस्य सप्तमी। ओके सर। पंचदिनेषु अपि संस्थापदं वक्तुं शक्नुमः, परन्तु पंचश दिनेषु तथैव उक्तवान्। पठामि महोदय। पंचश दिनेषु, पंचशब्दं बहुवचनशब्दम् अस्ति। पंचश दिनेषु, दिनशब्दस्य दिनेषु तथैव सप्तमी विभक्ति। पठतु, अग्रे पठतु। अहं पठामि महोदय। महोदय नमस्कारः महोदय। हा हन्त रोगपीडितस्य मम समीपे भवान् न भवति चेत् कथम् अहं जीवामि इति सुदर्शनः भयेन उक्तवान्। एतस्य कारणात् एव यजमानः रोगग्रस्तः जातः इति वदन्तः पत्नी पुत्राः च पञ्चरात् मुक्तं कृतवन्तः। किन्तु शुकः सुदर्शनाय द्रोहं न कृतवान्। परेद्युः एव सः गजगन्धिनी मूलिकं चञ्च्वा गृहीत्वा आगतवान्। शुकः हा हन्त अर्थात् किम्? हन्त हन्त हन्ति घ्नन्त हतः अयो अने महोदय। अयो अयो దుర్మార్గుడా అని అర్థం. దుర్మార్గుడా అని. దుర్మార్గుడు, ఓ దుర్మార్గుడా అంతే కదా మహోదయ. హంత హంతి హతః ఘ్నంతి అంటే అయ్యో అహం కథం జీవామి ఇతి ఉద్దేశే అర్థాత్ మరణం అన్నట్టు అన్నమాట. నువ్వు లేకుండా నేను ఎలాగ జీవించగలను. రోగపీడితస్య మమ సమీపే భవాన్ నా భవతి చేత్ కథం అహం జీవామి. అహం ఇదానీం రోగపీడితః భవామి. త్వం न अस्ति चेत् अहं कथं जीवामि.
इति सुदर्शनः उक्तवान्। भवान् बहिः गच्छति सुदर्शनः चेत् भयेन उक्तवान्। भयेन उक्तवान् अहं बहिः भयेन गच्छति चेत् अहं न जीवामि अहं विना कथं जीवामि विना सुखम् एतस्य अहं न जीवामि इति तस्य चिन्ता अस्ति। आम् महोदय एतस्य कारणात् एव यजमानः रोगग्रस्तः जातः इति वदन्तः पत्नीपुत्राः च पञ्चरात्रात् मुक्तं कृतवन्तः। पञ्जरात् मुक्तं कृतवन्तः। केन मुक्तं कृतवन्तः? पञ्जरात् शुकं पञ्जरात् मुक्तं कृतवन्तः। सुदर्शनस्य पत्नी पुत्राः के कृतवन्तः? मुक्तं के सुदर्शनस्य पत्नी पुत्राः शुकं पञ्जरात् मुक्तं कृतवन्तः। किन्तु शुकः सुदर्शनाय द्रोहं न कृतवान्। शुकः सुदर्शनं द्रोहं न कृतवान्। सुदर्शनाय द्रोहं न कृतवान्। द्रोहं दुह्यते इति वयं कुर्मः चेत् चतुर्थी विभक्ति अपादानकारकं भवति। सुदर्शनाय परेद्युः अर्थात् अन्येद्युः शुकः गज राजगन्धि मूलिकां चम्च्वा गृहीत्वा आगतवान्। चञ्च्वा अर्थात् किमस्ति? मुक्कुतो पट्टुकोनि मुक्कुतो पट्टुकोनि వచ్చింది రాజగంధి మూలికను। अस्तु अग्रे अन्य कोऽपि? धन्यवादः महोदय। धन्यवादः उमासुन्दरी महोदय। तो अन्य कोऽपि अग्रे आगच्छतु, अवकाशः अस्ति, पुनः न मिलति। वैद्यः तदा मूलिकया औषधं कृत्वा चिकित्सा कृतवान्। सम्यक् नास्ति, तदैव न दृश्यते, क्षम्यताम्। यदा सुदर्शनः सम्पूर्णतया रोगविमुक्तः जातः तदा सः शुकं दृष्ट्वा भवतः साहाय्येन अहं पुनः जीवनं प्राप्तवान्। अतः भवन्तः इतः निर्गच्छति चेत् अहं विरोधं कर्तुं न शक्नोमि। किन्तु भवान् अत्रैव तिष्ठति चेत् मम महान् सन्तोषः भवति इति उक्तवान्। अर्थात् किं स्वातन्त्र्यं दत्तवान्? गन्धमूलिकां वैद्यः ददातु। या मूलिका वैद्यः उक्तवान्
सा मूलिका सा मूलिकां वैद्यः या मूलिकां वैद्यः उक्तवान् सा मूलिकां सा मूलिकां नास्ति यां मूलिकां वक्तुम् आवश्यकम् यां मूलिकां वैद्येन उक्तं यां मूलिकां वैद्येन उक्तं तां मूलिकां वैद्येन उक्तं चिकित्सां कृतवान् तदा सुदर्शन स्वास्थ्य पुनः स्वास्थ्यम् अभवत्। अहं न दृष्टवान् सम्यक् न स्वास्थ्यं जातः तदा दृष्ट्वा भवतः सहायेन अहं पुनः जीवनं प्राप्तवान्। सुदर्शनम् उक्त्वा भवतः सहायेन अहं जीवनं पुनः जीवनं प्राप्तवान्। अतः भवान् मम समीपं न भवेत् तस्य अहं सन्तोषं न भवति इति उक्तवान्। अतः भवान् इतः निर्गच्छति चेत् अहं विरोधं कर्तुं न शक्नोमि। अहं विरोधं भवान् गच्छति चेत् अहं किमपि अभ्यन्तरं न ददामि। अहं भवान् गच्छति चेदपि अहं सन्तोषं न उक्तवान् विरोधं न कर्तुम् इति उक्तवान्। विरोधं न कर्तुं न शक्नोमि। अहं विरोधं न कर्तुं शक्नोमि किन्तु अत्रैव तिष्ठति चेत् अहं सन्तोषः मम सन्तोषः भवति इति उक्तवान् सुदर्शनः। सन्तोषः भवामि इति उक्तवान्। किमस्ति यां मूलिकां उक्तवान् तां मूलिकां कः आनीतवान्? तया मूलिकया राजः वैद्यं कृतवान्। तदनन्तरं धनिकः स्वास्थ्यः अभवत्। स्वास्थ्यानन्तरं धनिकः सुदर्शनः सुखं प्रति उक्तवान्। किम् उक्तवान्? अहं रोगविमुक्तः अस्मि भवतः सहायेन। अहं बहु सन्तुष्टः अस्मि। इदानीं भवान् पञ्जरतः निर्गच्छति चेत् बहिः गच्छति चेत् अपि अहं किमपि अवरोधं न करोमि। यदि भवान् इच्छति चेत् गन्तुं शक्नोति, परन्तु भवान् गच्छति चेत् भवान् अत्रैव तिष्ठति चेत् मह्यं बहु रोचते, बहु सन्तोषः भवति इति उक्तवान्। महोदय परेद्युः पदविवरणं करोतु महोदय। परेद्युः मर्सट् रोज् परेद्युः न एक्साक्ट् पद परेद्युः इति व्याकरणशास्त्रम् परं द्युः परेद्युः अन्येद्युः मर्सट् रोज् अन्यद्युः परद्युः परा प्लस अद्युः परेद्युः परा प्लस अद्युः गुणसन्धि स्यात्। अहं चिन्तयामि गुणसन्धि इति चिन्तयामि। अद्य गुरुजी न आगतवान् स्यात्, सः किमपि सम्भाषणं
परम जुहु अहं न పరః पश्यामि। అద్యః పరం అద్యః कोऽपि అద్య అంటే ఇవాళ व्याकरणपण्डितः కదా अस्ति वा ఎలాగూ अत्र? परम आञ्जनेय महोदय अस्ति वा? जुहु అంటే రోజు. తెలుసండి సంధి ఏమైతుంది అది ఏ ఎందుకు వచ్చింది అక్కడ రెండు ఆనే కదా పరా गुणसन्धि परा प्लस अज्युः आ प्लस ए పరా పరా ప్లస్ అద్యుహు परा పరాద్యుహు प्लस पर परे प्लस अज्युः परेज्युः परा प्लस अज्युः पराज्युः भवति। పది పది परा प्लस अज्युः కాదు మహోదయ पराज्युः भवति। పరం పరం అయినప్పుడు అప్పుడు విసర్గ పోయి ఉసర్గ వచ్చి గుణసంధి అవుతుంది మహోదయ. పరేద్యుహు పరం పరహ పరహ ప్లస్ అద్యుహు పరేద్యుహు విసర్గ ఉకారమై గుణసంధి అయింది. పరేద్యుహు ओ आवश्यकं तत् కారం ఎక్కడ వచ్చింది అక్కడ ये नास्ति పరేద్యుహు ओ आवश्यकं। ఓ రావాలి विसर्गसन्धि भवेत् चेत् ओ आगच्छति ये न आगच्छति। ఏ వచ్చింది ఇక్కడ గుణసంధి అదే కదా మహోదయ. విసర్గ పోయి ఉకారం गुणसन्धि आ प्लस పరేద్యుహు ई आवश्यकं गुणसन्धि कृते। आ प्लस वो भवति। మహోదయ పరే आ प्लस वो भवति। परे आ प्लस ई द्युः, ये हाँ। भवति। अत्र మహోదయ आ प्लस ई आवश्यकं। परे अज्युः अर्थात् परेज्युः परे अज्युः परेज्युः वृद्धिसन्धि भवति खलु वा? परे अज्युः परेज्युः वृद्धिसन्धि स्यात्। పరహ పరహ ప్లస్ అద్యుహు परे अज्युः परेज्युः वृद्धिसन्धि परै आवश्यकं खलु। सो इति किमपि अन्य అప్పుడు ఇలా తీసుకోవచ్చు కదా మహోదయ. పరేత్ పరేత్ ప్లస్ ద్యుహు పరేత్ ప్లస్ ద్యుహు పంచమి తీసుకుంటే పరేత్ అక్కడ జస్వసంధి వచ్చి మళ్ళీ ద్యుహు పరేద్యుహు పరేత్ అలాగే తీసుకుంటే परेत् युः परेत् प्लस युः परेज्युः परेत् प्लस युः भवेत्। అప్పుడు అలాగే అవుతుంది కదా మోహన్. परेत् प्लस जुः नास्ति। परेत् प्लस युः भवेत् चेदपि द्युः। परेद्युः भवति। यदि परेत् प्लस युः आगच्छति युः अर्थात् किम्? जुहु అంటే రోజు. अहमपि व्याकरणपण्डितः नास्ति महोदय, अहं वक्तुं न शक्नोमि। वेङ्कटेश्वर महोदय आगतवान् स्यात् न आगतवान् स्यात्। सः किमपि सम्भाषणं न करोति, अहं न दृश्यामि, तस्य नाम न दृश्यामि। अन्यः व्याकरणपण्डितः अस्ति वा? कमपि महोदय राजन् महोदय कोऽपि अस्ति वा? चिन्ता मास्तु, अग्रे अहं ज्ञात्वा वदामि। अग्रे गच्छामि। गच्छति काले तदनन्तरम् इति उक्त्वा पञ्जरतः बहिः उड्डीय निर्गमः। तदनन्तरं भवान् सहायेन अत्रैव निष्पद्यते चेत् मम तदा शुकः पठति पठतु। बहु भवत्याः नाम किं? पठतु। पठामि वा महोदय? का अलिवेलु महोदय। हम्म। पठामि वा महोदय? तदा महोदय पठतु महोदय पठतु। तदा सुखः बहुकालानन्तरं मम बन्धुजनान् दृष्ट्वा आगतवान्। आगमनसमये पुनः शीघ्रमेव प्रत्यागच्छति इति उक्त्वा अपि आगतवान्। भवान् मम कृते बहुधनस्य व्ययं कृतवान्। प्रत्युपकाररूपेण अहं भवतः प्राणान् रक्षितवान्। अतः इदानीं भवता मम स्वातन्त्र्यस्य विरोधः न कर्तव्यः। स्वातन्त्र्यस्य विरोधः न कर्तव्यः इति उक्त्वा पञ्जरतः बहिः उड्डीय निर्गतवान्।
अध्याय परिच्छेदः अध्याय महोदय सुखः किञ्चित् कालं तस्य बन्धुजनान् दृष्ट्वा एव गतवान् पुनः सुदर्शनस्य समीपे आगत्य सः सुखः वदति शीघ्रमेव प्रत्यागच्छति अहम् उक्त्वा अपि आगतवान् भवान् मम कृते बहु धनं समर्पयित्वा मां क्रीतवान् अहमपि भवतः कृते प्रत्युपकाररूपेण भवतः प्राणान् रक्षितवान् इति सुखः वदति अतः इदानीं भवता मम स्वातन्त्र्यस्य विरोधः न कर्तव्यः सुदर्शनः स्वेच्छया सुखं बहिः गन्तुम् अवकाशं कल्पितवान् सुदर्शनः विरोधभावः न जातः इति उक्त्वा पञ्जरतः बहिः उड्डीय निर्गतवान् इति सुखः सुदर्शनं पृष्टवान् सम्यक् वा महोदय सम्यक् एव किञ्चित् अवगाहनलोपमस्ति सुखः बहुकालानन्तरं मम बन्धुजनान् दृष्ट्वा आगतवान् तदा सुखः उक्तवान् यदा यदा धनिकः उक्तवान् यदि भवान् अत्र एव तिष्ठति चेत् मम महान् सन्तोषः भवति इति उक्तवान् खलु तदनन्तरं सुखः उक्तवान् किम् उक्तवान् अहं बहिः गतवान् बहिः गत्वा बहुकालानन्तरं मम बन्धुजनान् दृष्ट्वा आगतवान् आगमनसमये अहं तेषां प्रति उक्तवान् तान् उक्तवान् तेषां प्रति उक्तवान् पुनः शीघ्रमेव आगमिष्यामि इति उक्तवान् आगमनसमये पुनः शीघ्रमेव प्रत्यागच्छामि इति उक्त्वा अपि आगतवान् तत्र बन्धुजनान् कृते सः तथैव वचनं दत्वा आगतवान् महान् परन्तु भवान् मम कृते बहुधनस्य व्ययं कृतवान् धनं दत्वा मां कृतवान् बहुधनं व्ययं कृतवान् बहुधनस्य व्ययं कृतवान् धनस्य व्ययं कृत्वा मां कृतवान् परन्तु अहमपि राजमूलिका आनीय अहं भवतः ऋणेन विमुक्तम् अभवत् इति सुखः उक्तवान् सो प्रत्युपकारेण अहं भवतः प्राणान् रक्षितवान् राजमूलिकाम् आनयित्वा प्राणान् रक्षितवान् तत्कारणात् इदं ऋणमुक्तः अभवन् अहं ऋणमुक्तः अभवम् अतः इदानीं मम स्वतन्त्रेण गन्तुं शक्नोमि इति मत्वा अहं गच्छामि अहम् इदानीं भवता मम स्वातन्त्र्यविरोधं न कर्तव्यः कर्तुं सम्यक् नास्ति इति विधि नास्ति इति उक्तवान् इदानीं विरोधं कर्तुं न शक्नोति किमर्थम् अहं ऋणमुक्तः महोदय आनीतवान् स तत्समये बन्धुजनान् दृष्टवान् अतः शीघ्रमेव पुनः आगच्छति अर्थं किल बन्धुजनाः इति कारणेन उक्तवान् किमर्थं प्रत्यागतवान् कथम् उक्तवान् अहं ऋणमुक्तः इदानीं अहं ऋणमुक्तः भवामि
तदनन्तरं राजमूलिका दानानन्तरम् अहं ऋणविमुक्तः भवामि, तत्कारणात् अहं प्रत्यागच्छामि इति उक्तवान्। विश्वासं जनान् दृष्ट्वा आगतवान्, आगमन पुनः शीघ्रमेव प्रत्यागच्छामि అంటే while bringing the mulika he has seen the relatives ana అర్థం ఏంది యాక్చువల్ గా? यदा यदा मूलिकां आनय समये बन्धुजनान् दर्शितवान्। तत्समये बन्धुजनान् आश्वासं दत्तवान्। किम् आश्वासं दत्तवान्, किम् उक्तवान्? अहम् इदानीं गच्छामि, धनिकस्य आरोग्यं सम्यक् भवति राजमूलिका कृते, तदनन्तरम् अहं ऋणमुक्तः भवामि। सो ऋणमुक्तः स्वातन्त्र्यं स्वीकृत्य आगन्तुं शक्नोमि। तो इति भावेन तेषां प्रति आश्वासं दत्तवान्, अहं पुनः आगच्छामि, प्रत्यागच्छामि इति उक्तवान्। कः सुखः? केन उक्तवान्? बन्धुजनैः। विश्वासं प्रकटितवान् बन्धुजनान् आगतवान्, धनिकस्य आरोग्यं सम्यक् अभवत्। इदानीं धनिकं वदति, किं वदति? धनिकं वदति, अहं मम कारणेन भवान् आरोग्यं प्राप्तवान्, भवान् धनं दत्वा मां क्रीतवान्, सम्यक् एव, अधिकधनं दत्तवान्, मां क्रीतवान्, अहं ऋणग्रस्तः अभवत्, सम्यक् अस्ति। परन्तु इदानीम् अहं मूलिकाम् आनयित्य भवतः ऋणमुक्तः अभवम्। వింటున్నానంతే. భవతः ప్రాణాన్ రక్షితవాన్ అంది కదా మహోదయ. రక్షితవాన్, తత్కారణాత్ ऋणमुक्तः अभवान्। ऋणमुक्तः अभवान्। तत्कारणात् अहं गन्तुम् इच्छामि। भवान् मां स्वातन्त्र्यं, मम स्वातन्त्र्यं अविरोधं कर्तुं न शक्नोति इति उक्तवान्। इतः पूर्वं ऋणविमुक्तः न आसीत्, इदानीं ऋणविमुक्तः, तत्कारणात् गच्छामि इति उक्त्वा पञ्जरतः उड्डीय निर्गतवान्, बहिः आगतवान्। अग्रे पठतु कोऽपि, अन्य कोऽपि पठतु। अस्तु महोदय। अहं पठामि महोदय। मम नाम कौण्डिन्य। नमः सर्वेभ्यः। गच्छति काले सुदर्शनः सुखेन जीवति स्म। एवं हि सति कतिपयदिनान्तरं सः सुखः पुनः सुदर्शनस्य समीपम् आगत्य, भवतः गृहस्य जीवनमेव मह्यम् अतीव रोचते। मम बन्धुजनैः सह स्थातुं मम मनः न प्रवर्तते, अतः भवता सह अत्र एव स्थातुम् आगतवान् इति याचितवान्। अर्थात् किञ्चित् कालादनन्तरं सुदर्शनः सुखेन सह जीवति। बहुदिनानन्तरं कतिपयदिनान्तरम्, अर्थात् बहुदिनं महोदय। किञ्चित् दिनानन्तरं, केचन दिनानन्तरं सुखः पुनः सुखः सुदर्शनस्य पृष्टवान्, भवतः गृहस्य समीपम् आगतवान्। सिम्पल् सेण्टेन्सेस्। समीपम् आगतवान्, सुदर्शनस्य समीप आगतवान्, तदनन्तरं उक्तवान्।
भवान् भवान् युष्मद्गृहस्य गृहे जीवनमेव मह्यम् अतीव रोचते। मम इदानीं गृहे मम जीवनं मम सम्यक् अस्ति। मम जीवनम् अत्रैव सम्यक् अस्ति। भवतः गृहः एव सम्यक् अस्ति। अत्रैव सम्यक् अस्ति। मम बन्धुजनैः सह स्थातुं मम न बन्धुजनैः सह तत्र गमनं मम न इच्छामि। मम मनः न इच्छति इति पृष्टवान्। अतः भवता इति उक्तवान्। अतः भवता सह अत्र एव स्थातुम् आगतवान् इति। पुनः अत्रैव निवासं करोमि। अत्रैव निवासं करोमि। अत्रैव महान् सन्तोषः भवति। अत्रैव सम्यक् अस्ति इति उक्त्वा मत्वा आगतवान्। इति मत्वा आगतवान्। सो आगतवान् अस्ति। याचितवान् अपि। अत्रैव पर्मिशन् अनुग्रहं ददातु। अत्र निवासं कर्तुम् अनुज्ञां ददातु इति अपि याचितवान्। अर्थात् अनुज्ञां पृच्छति। महोदय सतिसप्तमी न गच्छति काले सतिसप्तमी किञ्चित् गच्छति काले सुदर्शनः सुखेन करेक्ट्। सत्सप्तमी प्रयोगं गच्छति काले। गच्छति गच्छन् गच्छति कालः गच्छन् कालः गच्छति काले सुखेन जीवति। गच्छन् काले सुखेन जीवति। द्वे क्रिया अस्ति खलु। एककार्यं गच्छन् समयं కానీ మహోదయ సతీ సప్తమి అంటే కనుక రెండు కర్తలు రెండు క్రియలు అంటారు కదా. ఇక్కడ రెండు కర్తలు ఎక్కడున్నాయి? కాలः గచ్చతి సుదర్శనः జీవతి. కాలం గడిచే కొద్దీ ఆయన సుఖంగా ఉన్నారు అంతే కదా మహోదయ. గడిచిన సమయంలో గచ్చతి కాలే ఆ సమయంలో సుఖంగా ఉన్నారు అంతే. అది రెండవ కర్త ఎక్కడున్నారు? సుదర్శనः గచ్చతి కాలం. అంటే కాలం గడిచినది. సుదర్శనుడు సుఖంగా జీవించారు. సుదర్శనుడు కాదు గడిచినది. కొంతకాలం గడిచిన తర్వాత సుదర్శనుడు జీవంగా ఉన్నాడు. రెండు కలిపి ఒకేసారి. శారదామాత కాలం గడుస్తున్న కొద్దీ ఇప్పుడు రెండు కదా. అక్కడ రెండు ఉన్నాయి అక్కడ. ఒకటి గచ్చన్, రెండోది జీవనం. కాలః సుదర్శనః. గచ్చనం అయింది ఏమిటి? సుదర్శనుడు. గచ్చింది వెళ్ళింది కాదు కదా. కాలం వెళ్ళింది. కాలం గచ్చన్ గచ్చతి కాలే కాలం అభవత్. కించిత్ కాలం అభవత్. తత్సమయం సుదర్శనः సుఖం జీవనం కృతవాన్. సో జీవనం సుఖం సుదర్శనः జీవనం అన్వయం. గచ్చన్ గమనం కాలం కాలः అన్వయం. అవగతమస్తి ఖలు. మహోదయ కానీ ఇది స్మా ప్రయోగం అంతే కదా మహోదయ. స్మా ప్రయోగం పాస్ట్ ప్రెసిడెంట్స్ కొతే అంతే మహోదయ. స్మా ప్రయోగం అంతే. ఇది స్మా ప్రయోగం కరెక్టే. సతీ సప్తమి ప్రయోగంలో స్మా ప్రయోగం. సతీ సప్తమి ప్రయోగంలో ఏ కాలమైనా ఉపయోగించవచ్చు. గతకాలం ఉపయోగించవచ్చు, భవిష్యత్ కాలం ఉపయోగించవచ్చు, ఏ కాలమైనా ఉపయోగించవచ్చు. మీరు జీవతి స్మ కెన్ బి ఎనీ క్రియ. భవిష్యత్ కాలం ఉండొచ్చు, వర్తమాన కాలం ఉండొచ్చు, భూతకాలం పాస్ట్ ప్రెసిడెంట్స్ ఉండొచ్చు, ఏదైనా ఉండొచ్చు అక్కడ. జీవతి స్మ వక్తుం శక్నోతి సుఖేన అజీవయత్ अपि वक्तुं शक्नुमः. సుఖేన జీవయిష్యతి వక్తుం అంటే ఇక్కడ గడచిన కాలంలో సుదర్శనుడు సుఖంగా జీవించాడు. ఆ గడిచిన కాలం అంతే కదా సమయంలో మహోదయ. అక్కడ ఏమో మహోదయ సతీ సప్తమి అంటే సతీ సప్తమి ప్రయోగానికి ఏముండాలి? రెండు కారణాలు ఉండాలి. రెండు కర్తలు, ఇద్దరు కర్తలు
రెండు రెండు క్రియలు కారణాలు రెండు కర్తలు ఉండాలి ఉమ్. కదా. రెండు కారణాలు రెండు కర్తలు ఉన్నాయి ఇక్కడ. ఉన్నాయి కదమ్మా, రెండు కర్తలు, రెండు ఒకటి కాలము, రెండోది క్రియలు. సుదర్శనం. గచ్చతి జీవతి రెండు క్రియలే కదా. గచ్చతి కన్సర్న్ టు కాలం, నాట్ టు సుదర్శనం. అదే కాలం ఇందాక చెప్పారు. గచ్చతి సుదర్శన జీవతి. కాలం గడిచే కొద్దీ అని చెప్పారు, కరెక్టేనండి. కాలం గడిచే కొద్దీ సుదర్శనుడు సుఖంగా జీవించసాగాడు. ఇంకా అర్థం కాలే మీకు సార్ గారు. గడిచేది కాలం అమ్మా, సుదర్శనుడు కాదు. నాకు సరే అర్థమైంది. మహోదయ, అస్తు మహోదయ, అస్తు అస్తు. గడిచే క్రియ ఏమో కాలానికి సంబంధించింది, జీవనం క్రియ ఏమో సుదర్శనికి సంబంధించింది. కాబట్టి రెండు క్రియలు, రెండు మనుషులు ఉన్నారు అక్కడ, ఇద్దరు, రెండు వస్తువులు ఉన్నాయి అక్కడ, రెండు కర్తలు ఉన్నారు. అది చెప్పేది. సమ్యక్ భవత్యాः దృష్టికోణం సమ్యకేవ సత్సత్వమే ప్రయోగం ఇది. ధన్యవాదः మహోదయ. अग्रे गच्छामः. किन्तु सुदर्शनः को भवति, कः भवति, कः का? अहं पठामि। पठतु महोदय। किन्तु सुदर्शनः सुखस्य वचनं न अङ्गीकृतवान्। यत्र कुत्रापि गच्छतु इति सुखं पुरतः प्रेषितवान् च। किन्तु सुदर्शनः सुखस्य वचनं न अंगीकृतवान्। यत्र कुत्रापि गच्छतु इति सुखं पुरतः प्रेषितवान् च। एवं रीत्या अर्थात् सुखस्य वाक्यं श्रुत्वा सुदर्शनेन कथितम् अपि सुखं न स्वीकृतवान्, सुखस्य प्रार्थना न स्वीकृतवान्। गच्छतु अग्रे निवासयतु, इतर कुत्रापि निवासयतु इति उक्तवान्। तदनन्तरं पठतु। याचितं सुदर्शनं न अङ्गीकृतवान्। सम्यक् सुरेशबाबु महोदय। अस्तु, वदतु महोदय, कृष्णमूर्ति महोदय। एवं रीत्या वेतालः कथां समाप्य महाराजा सः सुखः सुदर्शनस्य प्राणान् अपि रक्षितवान्। एतादृशस्य सुखस्य कृते अपि आश्रयं दातुं सः किमर्थं निराकृतवान्? सः मान्त्रिकसुखः इति सुदर्शनः अपि विश्वासं कृतवान् वा? एतस्य संशयस्य उचितम् उत्तरं भवान् न जानान् अपि यदि न वदति तर्हि भवतः शीर्षः सहस्रगाच्छिन्नं भवति इति तूष्णीम् अभवत्। तूष्णीमर्थात् सैलेन्स्। सहस्रधा गद महोदय, ఇక్కడ सहस्रधा చిన్నం భవతి। सहस्रधा चिह्नं। इत्र अर्थं किमस्ति? तथैव उक्त्वा समाप्तानन्तरं वेतालेन विक्रमस्य प्रश्नं पृच्छावान्। महाराजा सुखः सुदर्शनस्य प्राणं रक्षितवान्, किमपि कारणात् सुदर्शनः सुखान् आश्रयं न ददाति। कारणं किमस्ति? किमर्थं धनिकः न आश्रयं दत्तवान्, आश्रयं न दत्तवान्? सुदर्शन एव सहि सुखः मान्त्रिकः सुयाति विश्वासं कुर्वती वा इति। एतस्य प्रश्नात् उत्तरान् ददातु। न ददाति चेत् तव शीर्षः सहस्र शिरः भवतः शिरः सहस्रच्छेदनं चिह्नं भवति इति उक्त्वा मौनं कृतवान्। सहस्रधा चिह्नं भवति।
सहस्रदाचिह्नं सहस्रदाचिह्नं भवति इति उक्त्वा कः उक्तवान्? विक्रमार्क हा? वेताल वेताळ उक्तवान्। वेताल कम् उक्तवान्? विक्रमार्कस्य विक्रमार्कपति विक्रमार्कप्रति उक्तवान्। विक्रमार्कपति वेताळः उक्तवान्। तदनन्तरं सुरेशबाबु महोदय पठतु। सुरेशबाबु शक्नोति वा? महोदय पठतु। तदा त्रिविक्रमः एवम् उक्तवान्, सः मान्त्रिक शुकः इति विश्वासं कृतवान् एव। यद्यपि तस्य समीपे पर्याप्तं धनम् आसीत्। पत्न्याः पुत्राणां च समीपे सः प्रियः आदरणीयः च आसीत्। न्यापि कयाचित् अनिर्वचनीय चिन्तया कदापि कयाचित् अनिर्वचनीय चिन्तनाय सः पीडितः आसीत्। चिन्तया सः पीडितः आसीत्। तदपि सत्यमेव, किन्तु शुकः मधुरवचनैः सूचनाभिः तस्य चिन्तां दूरीकृतवान्। तस्मादेव कारणात् सुदर्शनः शुकाय स्वातन्त्र्यं दत्तुं न अङ्गीकृतवान्। दातुं शुकाय स्वातन्त्र्यं दातुं न अङ्गीकृतवान्। तस्य रोगस्य निवारणार्थं शुकः राजगन्धिमूलिकाम् आनीय पुनः बन्धुजनानां समीपं गच्छामि। मम स्वातन्त्र्यम् अवरोधः मास्तु इति उक्तवान्। तस्य वचनेन बन्धुजनानां विषये मानवस्य कर्तव्यं किम्? आत्मीयता नाम कीदृशी इति सुदर्शनः ज्ञातवान्। सः मानवसादृशः शुकः। मानवसदृशः शुकः। अनेके जनाः स्वशक्त्या సాధితుం అసమర్థः। అక్కడ స్వశక్త్య మహోదయ సాధయితుం అసమర్థాः। అన్యాన్ ఆశ్రిత్య ఆత్మీయాన్ సర్వాన్ విస్మరంతి। तथा एषः चतुरः शुकः आत्मीयान् प्रति कर्तव्यप्रज्ञां विस्मृश्य सुदर्शनस्य समीपे सुखजीवनम् अपेक्षितवान्। सुदर्शनस्य गृहे
आहारार्थं क्लेशः आहारार्थं क्लेशः नास्ति। क्लेशः नास्ति। हम्म। शुकस्य एतत् ఇక్కడేందో కనిపించడం లేదు గురుగారు. దౌర్బల్యం దౌర్బల్యం నివారయితుం ఏవ సుదర్శనः స్వగృహే ఆశ్రయం దాతుం నిరాకృతవాన్ इति। कोऽपि वदतु, भवान् वक्तुं शक्नोति? सम्यक् एव वक्तुं शक्नोति सुरेश बाबू महोदय? లేదు గురుగారు, చాలా वक्तुं మీరు కొంచెం ఎక్స్ప్లెయిన్ చేయండి ప్లీజ్. आरम्भं करोतु, मिलित्वा कुर्मः। కలిసి చెప్పండి, మొదలెట్టండి. తదా త్రివిక్రమः ఏవం ఉక్తవాన్. त्रिविक्रमः उक्तवान्। त्रिविक्रमकः बेत विक्रमादित्यः। విక్రమాదిత్య ఏవం उक्तवान्। किम् उक्तवान्? सः मान्त्रिक शुकः इति। एतत् शुकः मान्त्रिक शुकः विश्वासं कृतवान् एव। एतत् शुक विश्वासं एव कृतवान्। यद्यापि तस्य समीपे विश्वासं कृतवान्। शुकः विश्वासं कृतवान्, सम्यक् विश्वासं प्रदर्शितवान् खलु? आं महोदय। यद्यापि तस्य समीपे यद्यपि तस्य समीपे तस्य समीपपर्याप्तं धनम् आसीत्। समीपे पर्याप्तं धनम् आसीत्। कस्य समीपे? राजा समीपे, सुदर्शन। पत्न्याः पुत्राणां च समीपे सः प्रियः आदरणीयः च आसीत्। पत्न्याः पुत्राणां च समीपे सः प्रियः आदरणीयः च आसीत्। तो इदानीं तस्य समीपे अधिकं धनं न आसीत् खलु? आं महोदय। सर्वं दानं कृतवान्। तो पर्याप्तं धनम् अपर्याप्तं नास्ति, पर्याप्तमस्ति। सो तत्कारणात् पत्न्याः पुत्राणां च समीपे सः प्रियम् आदरणीयः च आसीत्। तो इदानीं धनिकः पत्नी पुत्रेण सह सम्यक् जीवनं करोति आदरणेन। तथापि कदापि कयाचित् निर्वचनचिन्तया सः पीडितः आसीत्। पूर्वकाले किमपि अनावश्यक शुकम् आगमनपूर्वे सुखस्य आगमनं पूर्वे सः धनिकः पत्नीय पुत्राणाम् अस्य प्रियः आदरणीयः आसीत्। पत्न्याः पुत्राणां च समीपे सः प्रियः आदरणीयः च आसीत्। कदापि कदाचित् तत्समये एव पत्नी पुत्र सह आदरणीयता आसीत्, परन्तु किमपि अन्यकारणेन सः चिन्तितः आसीत्। अन्यकारणेन अनिर्वचनीयचिन्तया सः पीडितः आसीत्। अनिर्वचनीयचिन्ता किमस्ति? अहम् धनिकः अस्मि, किमपि सम्यक् कार्यं न करोमि इति चिन्तित्वा सः अनिर्वचनीयचिन्ता आसीत् मनसि। तो परन्तु यदा दानधर्माणि कृतवान् तत् अनिर्वचनीयचिन्ता गता। तदपि सत्यमेव, तद्विषयमपि सत्यमेव। अनिर्वचनीयचिन्ता आसीत्, तदपि सत्यमेव। किन्तु सुखः स्वीय मधुरवचनैः उचिताभिः सूचनाभिः तस्य चिन्तां दूरीकृतवान्। तो स्वीयवचनैः किञ्चित् मधुरवचनैः सम्यक् कथानां श्रुत्वा
सुखस्य तस्य चिन्ता दूरीकृता मधुरवचनं श्रुत्वा सः तस्य चिन्ता दूरम् अभवत्। तस्मात् एव कारणात् सुदर्शनः सुखस्य स्वातन्त्र्यं दातुं न अङ्गीकृतवान्। तो सुखः सम्यक् मधुरवचनं श्रुत्वा तम् अधिक सन्तोषं दत्तवान्। तत्कारणात् सुखं त्यक्तुं न इष्टवान्, सः न इष्टवान्, सुदर्शनः न इष्टवान्, स्वातन्त्र्यं दातुं न इष्टवान् खलु। तस्य रोगस्य निवारणार्थं सुखः राजगन्धिमूलिकम् आनीय पुनः बन्धुजनान् समीपं गच्छामि। पुनः बन्धुजनान् समीपं गच्छामि, मम स्वातन्त्र्यम् अवरोधः मास्तु इति उक्तवान्। तो यदा मूलिकाम् आनीतवान् सुखः किम् उक्तवान्? मम बन्धुजनप्रीतिः अस्ति, जनानि सह निवसितुम् इच्छामि। पूर्वम् इच्छामि इति उक्त्वा गतवान् खलु। आम् आम् महोदय। इति सूचित्वा गतवान्। सो मम स्वातन्त्र्यम् अवरोधं मास्तु इति उक्तवान् खलु। आम् आम् महोदय। सो तस्य वचनेन बन्धुजनानां विषये मानवस्य कर्तव्यं किम् इति धनिकः अवगतं कृतवान्। सो आत्मीयता नाम कीदृशः इति सुदर्शनः ज्ञातवान्। आत्मीयता किमस्ति, कथं भवति बन्धुजनानां कृते। इतः पूर्वं सः आत्मीयता पूर्वं न आसीत्। पुत्राः सन्ति, पत्नी पुत्राः सन्ति, परन्तु आत्मीयता न प्राप्तवान्। इदानीम् आत्मीयता प्राप्तवान्। आत्मीयता विषये किञ्चित् अनुभूतवान्। कः? धनिकः। आत्मीयतस्य अनुभवं किमस्ति इति प्राप्तवान्। तत् आत्मीयता बन्धुजनेन भवति इति ज्ञातवान्। तस्य वचनेन बन्धुजनानां विषये मानवस्य कर्तव्यं किम् इति ज्ञातवान्। कः? धनिकः। सो तस्य बन्धुजन पत्नी पुत्राः सह तस्य कर्तव्यं किमस्ति इति ज्ञातवान् धनिकः। सः मानवसदृशः सुखः। अनेकजनाः स्वशक्त्या साधयितुम् असमर्थाः अन्यान् आश्रित्य आत्मीयान् सर्वान् विस्मरन्ति। अनेके जनाः स्वशक्त्या साधयितुम् असमर्थाः अन्यान् आश्रित्य आत्मीयान् सर्वान् विस्मरन्ति। आत्मीयान् बहवः जनाः, अनेके जनाः स्वशक्त्या साधयितुम् असमर्थाः अन्यान् आश्रितुम् आत्मीयान् सर्वान् विस्मरन्ति। अर्थात् किम्? अनेके जनाः, बहवः जनाः स्वशक्त्या साधयितुम् असमर्थाः, తన ఉన్న శక్తి తీసుకోలేరు, అసమర్థులుగా ఉంటారు. अन्यान् आश्रित्य अर्थात् अन्य जनान् आश्रित्य आत्मीयान् सर्वान् विस्मरन्ति। अन्यजनान् आश्रित्य जीवयन्ति, आत्मीयान् विस्मरन्ति। स्वसुखं कृते अन्यान् आश्रयन्ति, आत्मीयान् विस्मरन्ति सर्वे जनाः। तथा एव चतुरः सुखः आत्मीयान् प्रति कर्तव्यप्रज्ञां विस्मृत्य इति सुखः इदानीं किं करोति? आत्मीयान् प्रति किं कर्तव्यमस्ति तत् कर्तव्यं विस्मृत्य सुदर्शन समीपे आगच्छत् खलु। आत्मीयान् प्रति किमपि कर्तव्यम् अस्ति इति धनिकः ज्ञातवान्। इतः पूर्वं सः पत्नी पुत्रान् सह
आत्मीयता किमस्ति इति अवगतं न अभवत्। यदा सुखः बहिः गतवान् तत्समये आत्मीयता किमस्ति इति सः ज्ञातवान्। तदनन्तरं यदा सुखः आत्मीयान् विसृज्य आगतं तत्समये सुखः सम्यक् कार्यं न करोति इति सः चिन्तितवान्। धनिकः आत्मीयान् त्यक्तुं न सम्यक् नास्ति इति चिन्तितवान्। कः? सुदर्शनः। आत्मीयान् त्यक्तुं सम्यक् न भवति इति चिन्तितवान् खलु? अस्ति वा नास्ति वा? आम् आम् महोदय। अस्तु। सो तथा एव चतुरः सुखः आत्मीयान् प्रति कर्तव्यप्रज्ञां विस्मृत्य सुदर्शन समीपे सुखजीवनम् अपेक्षितवान्। तस्य कर्तव्यं विस्मृतवान्। कः? सुखः। सुखः। सुदर्शनस्य गृहे आहारार्थं क्लेशः नास्ति। सुखस्य एतत् दौर्बल्यं निवारयितुं तो सुखस्य दौर्बल्यम् अभवत्। इदानीम् आहारकृते सुदर्शनगृहम् आगतवान् खलु सुखः। तो सुखस्य एतत् दौर्बल्यं निवारयितुम् एव सुदर्शनः स्वगृहे आश्रयं दातुं निराकृतवान्। यदा सुदर्शनः सुखम् आश्रयं ददाति तत्समये सुखः कः भवति? आत्मीयान् कृते दोषः भवति। आत्मीयान् कृते दोषः भवति खलु। आत्मीयान् त्यक्त्वा आगच्छति तत्कारणात् तत् सम्यक् नास्ति। सुखः इतः पूर्वम् उत्तम सुखः उत्तम विचारः अस्ति। सुखस्य विचारः उत्तम विचारः। इदानीं दौर्बल्यम् अभवत्। तदेव उक्तवान् खलु सुखः यदि अवकाशं लभ्यते अहं मम मस्तिष्के दौर्बल्यम् आगच्छति इति उक्तवान् खलु। परन्तु सुदर्शन सुखस्य दौर्बल्य निवारणार्थं तद् दौर्बल्यम् इदानीं प्रकटितवान् सुखः। सो दौर्बल्यं दृष्ट्वा तस्य दौर्बल्यं निवारितुम् आवश्यकम् इति चिन्तयित्वा धनिकः आश्रयं न दत्तवान्। शुकः चिन्तया आहारं प्राप्तवान्। कदापि आहारं प्राप्नोति स्वतन्त्ररूपेण। दौर्बल्यं मास्तु। आहारकृते कुत्रापि तिष्ठामि इति दौर्बल्यं मास्तु। आत्मीयान् सह जीवयतु। ते कथं जीवन्ति भवान् अपि तथैव जीवतु। तस्य कर्तव्यमस्ति। आत्मीयान् प्रति तस्य कर्तव्यमस्ति। सो दौर्बल्यं मास्तु इति धनिकः सूचितवान् सुखम्। एवं महाराजस्य मौनभङ्गे जाते तत्क्षणमेव वेतालः शवेन सह अदृश्यः भूत्वा पर्ववत् वृक्षस्य शाखायां प्रलम्बमानः आसीत्। अस्तु, सम्यक् अस्ति। इदानीं वयं वेतालकथा समाप्तं कृतवन्तः भवन्तः सहायेन। अस्तु, धन्यवादः सर्वेभ्यः। प्रलम्बमानः वर्धतु। पुनः लम्बमानः प्रलम्बमानः। लम्बमानः अर्थात् वेलाट्टं यदा लम्बमानः प्रलम्बमानः
అధికం అధిపద దాని అదే అది అతిపద తత్పురుష అధిపద ప్రాది సమాసం ఓకే ప్రలంబమాన ప్రలంబమాన ప్రాది సమాసం. ఓకే సార్. ప్రాది సమాసం జ్ఞాతమస్తి ఖలు? మహోదయ నైతత్పురుషాదయ ప్రలంబమాన అంటే ప్రగతః లంబమానః. ప్రగతः లంబమానः. तत्र स्थापयामः. आगामी सप्ताहे स्यात् वयं पञ्चतन्त्रां कथां पश्यामः. आनन्दकुमार महोदयः भविष्यति स्यात्, अस्माकं गुरुजी अपि आगच्छति स्यात्. अहं प्रार्थयामि, पुनः तं प्रार्थयामि किं न आगतवान् इति. आगामिकक्षे विवरणविषये व्याकरणविषये अपि अधिकं ज्ञातुं शक्नुमः. सर्वेभ्यः आगच्छन्तु. एतत् कार्यक्रमं सम्यक् चालयितुं साहाय्यं ददातु इति प्रार्थयामि. अस्तु, अत्र स्थापयामः. इदानीं सन्देहः महोदय. काले वर्षति पर्जन्यः पृथ्वी सस्यशालिनी अपि सप्तमी अभवत् सर अकड. काले वर्षतु पर्जन्यः नास्ति तत्र, तत् सत्सप्तमी प्रयोगं नास्ति तत्र. अस्ति अध्याहारं काद अकड नास्ति. काले वर्षतु पर्जन्यः अस्ति नास्ति तत्र. तत्र कार्यकारणभावं तत्र विशेषं कथमस्ति तत्र. काले वर्षतु पर्जन्यः काले वर्षतु सप्तमी प्रयोगं नास्ति खलु तत्र. లేదు మహోదయ. सत्सप्तमी प्रयोगे किम् आवश्यकं? सत्सप्तमी प्रयोगे द्वे कार्ये आवश्यकः स्तः खलु. द्वे कार्यं, प्रथमकार्यं द्वितीयकार्यं. प्रथमकार्यं कर्ता किमस्ति? कालः. कालस्य सप्तमी विशेष्यं किमस्ति तत्र? काले उक्तवती. काले सप्तमी काले वर्षति पर्जन्यः అది ఒకటి. वर्षति काले, वर्षति काले स्वीकर्तुं शक्नुमः. वर्षति वर्षति काले तत्समये. काले वर्षति पर्जन्यः. पंचमी तत्पुरुष सप्तमी नास्ति तत्र. वर्षति एकवचन प्रयोगमस्ति. प्रथमाविभक्ति एकवचन प्रयोगमस्ति. ओके महोदय. प्रथमाविभक्ति एकवचन प्रयोगमस्ति. सप्तमी प्रयोगं नास्ति. वर्षति नास्ति तत्र. काले वर्षति पर्जन्यः वर्षति. कालः न वर्षति. तद् वर्षति कालस्य नास्ति. वर्षति प्रयोगं पर्जन्यः अस्ति. पर्जन्यः సకాలంలో సకాలం నందు వర్షములు పడుగాక. కాలే महोदय तत्र वर्षति नास्ति. वर्षतु लोट् लकारः अस्ति. काले वर्षतु प्रार्थना, आज्ञा प्रार्थना, तत्र प्रार्थना सूचकं. काले वर्षतु वर्षति न. काले वर्षतु पर्जन्यः. काले वर्षतु पर्जन्यः. वयं पर्जन्यदेवतां प्रार्थयामः यत् सः सकाले वर्षं ददातु इति. पर्जन्यः वर्षतु. तत्र सत्सप्तमी प्रयोगमेव नास्ति. तत्र पर्जन्यः कर्ता अस्ति. तत्र सत्सप्तमी सप्तमी विभक्त्यां द्वे पदे एव नास्ति. न स्तः. करेक्ट. सम्यक् अस्ति. सम्यक् अस्ति खलु? अवगतं खलु शारदा माता? एवं सन्देहः अवगतं महोदय. अवगतं खलु? आं महोदय. इदानीं समाप्तं कुर्मः. आं महोदय. प्रार्थनागीतं गायति खलु? आं महोदय. प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीन् महिषाः
गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकः समस्ताः सुखिनो लोकाः भवन्तु समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधना सदना सन्तु जीवन्तु शरदां शतं सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांतिः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांतिः सर्वे जनाः सुखिनो भवन्तु स्वस्ति। धन्यवादाः। धन्यवादाः महोदय। इदानीं जनगणना पौ महोदय जनगणना गायामः। अस्तु अस्तु धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः गुरुदेव। जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल गंगा विंध्य हिमाचल यमुना गंगा जलधिरंगा तव सुधनानि त्यागे तव सुभाषितमागे गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता जय जय हे हे जय हे जय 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 हे जय हिंद जय हिंद जय श्री जय श्री धन्यवादः महोदय। उमासुंदरी महोदय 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 ధన్యవాదాలు గురుగారు. ధన్యవాదాः महोदय। उमासुंदरी महोदय చెప్పండి మహోదయ।